जय जय श्री सुदर्शना. This is Kamasika-Ashtakam, Step 2. Shriman Venkatanathārya Kavitārkika-Kesari Vedāntacārya-varyo me sannidhattāṃ sada hridi. Shrutīnām Shrutīnām bhāgam Vegavatyaśca dakshinam Kāmādadhivasanjīyāt Kaśchidadbhuta-kesari Tapanendvagni-nayanah Tāpānapachinotunah Tāpanīya-rahasyanām Sārah kāmāsika-harihi Ākantamaadi-puruṣam Kantīravamupari kuṇṭitāratim Vegopakanṭasaṅgāt Vimukta-Vaikunṭha-Bahumati-mupāse Bandhumakilesya jantoh Bandhura-paryanka-bandharamaniyam Vishama-vilocanamide Vegavati Pulinakeli-narasimham Swasthaneshu marudghanan niyamayan swadhina sarvendriyah Paryankasthira-dharana prakatita pratyangmukhavastitihi Rāyena pranipeduṣāṃ prabhurasau yogam nijam sikshayan Kāmānātanutātasesha-jagatāṃ Kāmāsika-kesari Vikasvara-nakhasvaru-kshatahiranya-vakshasthali Nirargala-vinirgala-drudhira-sindhu-sandhyayitaha
निरर्गलविनिर्गलद्रुधिरसिन्धुसन्ध्यायिता अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम् अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम् अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम् अहं प्रथमिका मितः प्रकटिता हवा बाहवः अहं प्रथमिका मितः प्रकटिता हवा बाहवः अहं प्रथमिका मितः प्रकटिता हवा बाहवः सटापटलभीषणे सरभसाट्टहासोद्भटे सटापटलभीषणे सरभसाट्टहासोद्भटे सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते स्फुरत्कृति परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपा कपटकेसरिन्दनुजडिम्भदत्तस्तना कृपा कपटकेसरिन्दनुजडिम्भदत्तस्तना कृपा कपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते त्वयि रक्षति रक्षकैखिमन्यैः त्वयि रक्षति रक्षकैखिमन्यैः त्वयि रक्षति रक्षकैखिमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैखिमन्यैः त्वयि च रक्षति रक्षकैखिमन्यैः इति निश्चितधीश्रयामि नित्यम् इति निश्चितधीश्रयामि नित्यम् इति निश्चितधीश्रयामि नित्यम् हरे वेगवती तटाश्रयं त्वाम् नृहरे वेगवती तटाश्रयं त्वाम् नृहरे वेगवती तटाश्रयं त्वाम् इत्थं स्तुतः सहृदिहाष्टभिर्येष पद्यैः इत्थं स्तुतः सकृतिहाष्टभिरेष पद्यैः इत्थं स्तुतः सकृतिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः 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 दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी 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 कामासिका नरहरिर्वितनोतु कामान् कामासिका नरहरिर्वितनोतु कामान् कामासिका नरहरिर्वितनोतु कामान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः आदित्तिकशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्य शिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः।